सुभद्रिकाङ्गां पीलवासिनीं दुर्गिरे स्मृता हरशिवेतिमशेषजन्तु स्वस्तै स्मृता मतिमतीव शुभान् ददासि। दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्दर्शिता। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। प्रातः पूजनार्थे सर्वोपचारार्थे गन्धाक्षदपुष्पैः सम्पूज्य अथ धूपः। वनस्पतिरसोद्भूतो गन्धाढ्यो गन्ध उत्तमः। अग्रेयः।